അധാ അന്നവരുപവിജ്ഞം വ്യഖ്യമ ഇ സ്മാഹുരാത്രേ ആദയോ മഹർഷയ രക്തോ മഹാൻ സകളമസ്തൂർണ ശഗുനഹൃദ സാരോ ദീർഘശൂ രോധ്രശൂഗുഗന്ധിഗ്ര പാണ്ഡു പുണ്ഡരീഗ പ്രമോദോ ഗൗരസാരോ കാജനോ മഹിഷ ശൂഗോ दूषगकुसुमाण्डग लङ्गला लोहवालाख्या कर्दमा शीदभीरुगाः पतङ्गास्तवनीयाश्च ये शालय शुभाः स्वादुपागरसा स्निग्धा वृष्या बद्धाल्पवर्चस कषायानुरसा पथ्या लघवो मूत्रलाहिमाः शुगजेषु वरस्तत्र रक्तस्तृष्णातृदोषः महांस्तमनुकळमस्तं चाप्यनु ततः परे यवगाहायना पांसुबाष्पनैषधगादय स्वादूष्णा गुरवस्निग्धाः श्लेष्मपित्तलाः सृष्टमूत्रपुरीषाश्च पूर्वं पूर्वं च निन्दिताः स्निग्धो ग्राही लघु स्वादुस्तृदोषघ्नस्थिरोहिम षष्टिगोव्रीहिषुश्रेष्ठो गौरश्चासिदगौरद तद क्रमान्महाव्रीहि कृष्णव्रीहिजदूमुखाः कुक्कुडाण्डकलावाख्यपारावतकशूकराः वरगोद्दालगोज्ज्वालचीनशारदर्दुराः ഗധന കുരുവിശ്ച ഗുണൈരൽപ്പന്ത സ്മൃത സ്വാദുരം വിഭാഗോന്യോ വീഴ പി ഗുരു ബഹുമൂത്രപുരീഷോഷ്മാൃദോഷത്വ പാടല കങ്കുക്കോദ്രവനീവാഗാദിമം ലഘു തൃണധാന്യം പവനകൃത് ലേഖനം കഭ പിത്തഹൃ प्रियङ्गुर्बृमणी गुरु कोरदूष परं ग्राही स्पर्शे शीदो विशापः रूक्ष शीदो गुरु स्वादु सरो विड्वादकृद्यव वृष्यस्थैर्यकरो मूत्रमेद पित्तकभाञ्जयेद् पीनसश्वासकासोरुस्तम्भकण्ठ त्वगामयान् न्यूनोऽयवादनुयव रूक्षोष्णो वंशजोऽयव वृष्यशीदो गुरुस्निग्धो जीवनो वादपित्तः सन्धानकारी मधुरो गोधूम स्थैर्यकृत्सर पथ्या नन्दीमुखी शीता कषायमधुरा लघु मुद्गाढगीमसूरादि शिम्बीधान्यं विबन्धकृत् कषायं स्वादुसङ्ग्राहि कडुपागं हिमं लघु मेधश्लेष्मस्रपित्तेषु हितं लेभोपसेकयोः वरोत्रमुद्गोल्पचल राजमाशो निलकरो। रूक्षो बहुजकृद्गुरु उष्णाकुलत्था पागेम्लाह। म्लाः शुक्राश्मश्वासपीनसान्कासार्च कभवादांश्च घ्नन्दि पित्तास्रदाः परम् निष्पावो वादपित्तास्रस्तन्यमूत्रकरो गुरु सरो विदाही दृक्शुक्रकफशोभविषापः माषस्निग्धो बलश्लेष्ममलपित्तकरः सर गुरूष्णोऽनिलः स्वादु शुक्रवृद्धिविरेककृत् फलानि माषवद्विद्याद् काकाण्डोलात्मगुप्तयोः उष्णस्त्वच्यो हिमस्पर्शे केश्यो बल्यस्तिलो गुरु अल्पमूत्रकडु पागे मेधाग्निकभपित्तकृत् स्निग्धोमा स्वादुतिक्तोष्णा कभपित्तकरी गुरु दृक्शुक्रहृत्कडुपागे तद्वद्बीजं कुसुम्भजम् माशोत्र सर्वेश्ववरो यवग यवगशूगजेषु च नवं धान्यमभिष्यन्ति लघुसंवल्सरोषितं शीघ्रजन्म तथासूप्यं निस्तुषं युक्तिभर्जितम् मण्डपेयाविलेपीनामोदनस्य चलाघवं पूर्वं शिवस्तत्र मण्डो वादानुलोमन तृग्लानि दोषशेषघ्न पाजनो धादुसाम्यकृत् स्रोदो मार्दवकृत्स्वेदी सन्धुक्षयति चानलम् क्षुतृष्णाग्लानि दौर्बल्य पथ्या मलानुलोमनीपथ्या विलेबी विलेपी ग्राहिणी हृद्या तृष्णाघ्नीदीपनीहिता व्रणाक्षिरोगसंशुद्धदुर्बलस्नेहपायिनाम् सुधौद प्रसृद स्विन्नोत्यक्तोष्मा चौदनो लघु साधिदो भृष्टतण्डुल विपरीतो गुरु क्षीरमांसाद्यैर्यश्च साधित इति द्रव्यक्रियायोगमानाद्यैः सर्वमादिशेद् ब्रह्मण प्रीणनो वृष्यश्चक्षुष्यो व्रणहारस मौद्गस्तुपथ्यसंशुद्धव्रणकण्ठाक्षिरोगिणाम् वादानुलोमी कौलत्थो गुल्मतूनीप्रतूनिजित् तिलपिण्यागविकृति शुष्कशागं शाण्डागीवडगं दृघ्नं दोषलं क्लबनं गुरु रसाला ब्रह्मणी वृष्या स्निग्धा बल्या रुचिप्रदा श्रमक्षुतृट्क्लमहरं पानगं प्रीणनं गुरु विष्टम्भिमूत्रलं हृद्यं यथा द्रव्यगुणं च तल् लाजास्तृच्छर्द्य अधीसारमेहमेधः कासपित्तोपशमना दीपनालघवो हिमाः पृथुगा गुरवो बल्याः कभविष्टम्भकारिण धानाविष्टम्भिनी रूक्षा तर्पणी लेखनी गुरु सक्तवो लघव क्षुदृश्रमनेत्रामयव्रणान् घ्नन्दि सन्दर्पणाः पानाल् सद्य एव बलप्रदाः नोदगन्धरिदाल् न न निशायां न न भुक्त्वा न द्विजैच्छित्वा सत्तू नद्याद् न वा बहून् पिण्यागो ग्लवनो रूक्षो विष्टम्भीदृष्टिदूषण वेशवारो गुरुस्निग्धो बलोपजयवर्धन मुद्गादिजास्तु गुरवो यथा द्रव्यगुणानुगाः कुगूलकर्परभ्राष्ट्रकन्द्वङ्गारविभाजितान् एगयोनीं लघून् हरिणैण हरिणैणकुरङ्गर्क्ष गोगर्णमृगमातृकाः शशशम्भरचारुष्कशरभाद्या मृगाः स्मृताः लाववर्तीगवर्तीरक्तवर्त्मकुक्कुभाः कबिञ्जलोभचक्राख्यचगोरकुरुबाहव वर्तगोवर्तिगा चैव तित्तिरि क्रगरशिखी ताम्रचूडाख्यभगर गोनर्दगिरिवर्तिकाः तथा शारपदेन्द्राभवरडाद्याश्चविष्किराः जीवञ्जीवगदात्यूह भृङ्गाह्शुकचारिकाः लट्वाकोगिलहारीदकबोधचडगादय प्रदुदाः भेग गोधाहि स्वाविदाद्या विलेशयाः गोघराश्वतरोष्ट्राश्वद्वीभिसिंहर्षवानराः मार्जारमूषगव्याघ्रमृगबभृतरक्षवः चाशवांदादवायसाः चाषवान्दादवायसाः शशघ्नीभासकुरगृध्रोलूगकुलिङ्गगाः धूमिगा मधुहा चेदि प्रसहामृगपक्षिण वाराहमहिषन्यङ्गुरुरुरोहितवारणाः खङ्गो गवयश्च महामृगाः हंससारसकादम्बभगकारण्डवप्लवाः वलागोल्क्रोशचक्राह्वा मद्गुक्रौञ्जादयोपचराः मत्स्यारोहितपाढीनकूर्मकुम्भीरकर्कडाः शुक्तिशङ्घोद्रशम्बूगशभरीवर्मिचन्द्रिकाः चुलूगीनक्रमगरशिशुमारतिमिङ्गिलाः राजीचिलिजिमाद्याश्च मांसमित्याहुरष्टधा मृग्यं वैष्करिगं किं प्रादुदं च विलेशयं प्रासहं च महामृग्यम् अप्चरं मात्स्यमष्टधा योनिष्वजावी व्यामिश्र गोजरत्वादनिश्चिते आद्यान्द्या जाङ्गलानुपा मध्यौ साधारणौ स्मृतौ तत्र बद्धमलाः शीता लघवो जाङ्गलाहिताः पित्तोत्तरे वादमध्ये सन्निवादे कभानुगे दीवन कडुगपागे ग्राहीरुक्षो हिमः शश ईशदुष्णगुरुस्निग्धा ग्राही वर्तकादय तित्तिरिस्तेष्वपि वरो मेधाग्निबलशुक्रकृद्ग्राहीवर्ण्योऽनिलोद्रिक्तसन्निपादहर परं पत्य पथ्य श्रोत्रस्वरवयोदृशां तद्वच्च कुक्कुडो वृष्य ग्राम्यस्तु ശ്ലേഷ്മോ ഗുരു മേധാനലകരാ ഹൃദയാ കകരാ സോപചക്കാ ഗുരു സലവണ കാണകോധസോഷാ ശ്ലേഷ്മുക്ളാ പരം ഗുരുഷന്നിഗ്ധമധുരാ വർഗാശാദോയഥോത്തരം മൂത്രശുക്തോ ബല്യ वादघ्नाः कफपित्तलाः शीता महामृगास्तेषु क्रव्यादप्रसहाः पुनः लवणानुरसाः पागे कडुगा मांसवर्धनाः जीर्नर्षो ग्रहणीदोषशोषार्तानां परं हिताः नादिशीदगुरुस्निग्धं मांसमाजमदोषणं शरीरधातुसामान्याद् नभिष्यन्ति ब्रह्मणम् विपरीतमतोज्ञेयमाविगम् ब्रह्मणम् तुतल् शुष्ककासश्रमात्यग्निविषमज्वरपीनसान् कार्श्यम् केवलवादांश्च गोमांसम् सन्नियच्छति उष्णो गरीयान्महिषः स्वप्नदार्ढ्यबृहत्वकृल् तद्वद्वराः श्रमः रुचिशुक्रबलप्रदः मत्स्याः परं कभकराः चिलिचीमस्तृदोषकृत् लावरोहितगौधैणाः स्वे स्वेर्गे वराः परम् मांसं सद्योहदं शुद्धं वयस्थं च भजेत् त्यजेद् मृदं कृशं भृशं मेद्यं व्याधिवारिविषैर्हदम् पुंस्त्रियोः पूर्वपश्चार्धे गुरुणी गर्भिणी गुरु लघुर्योषिच्च दुष्पाल्सु विहङ्गेषु पुनः पुमान् शिरस्कन्धोरुपृष्ठस्य कट्या सघ्नोश्च गौरवम् तथामपक्वाशययोर्यथापूर्वम् विनिर्दिशेद् शोणितप्रभृतीनाम् च धातूनामुत्तरोत्तरम् मांसाद्गरीयो वृषण मेढ्रवृक्कयकृद्गुदम् शागम्पाढा षढीसूषा सुनिषण्णसदीनजं तृदोषघ्नं लघु ग्राहि स राजक्षववास्तुगं सुनिषण्णोऽग्निकृद्वृष्यस्तेषु राजक्षवः परं ग्रहण्यर्चो विकारघ्न तु वास्तुगम् हन्दिदोषत्रयं कुष्ठं वृष्यासोष्णारसायनी कागमाजी सरा स्वर्या चार्ङ्गेर्यम्लाग्निदीपनी ग्रहण्यर्षोऽनिलश्लेष्महितोष्णा ग्राहिणी लघु शार्ङ्गेष्टावद्गुजामृता वेत्राग्रबृहदीवाशा कुदिलीतिलपर्णिका മണ്ഡൂക പർണീ കർക്കോട കാരവെല്ല പർപ്പടാ നാടീകളായ ഗോജിഹ്വാർത്താകം വനതിക്തകം കരീരം കുലകം നന്ദി കുജൈലാശകുലാദനീ കഠില്ലം കേമ്പുഗം ശീതം തിക്തം പാകേ കടു ഗ്രാഹി കപ പിത്തജിൽ हृद्यं पडोलं कृमिनुत् स्वादुपागं रुचिप्रदं पित्तलं दीपनं भेदि वादघ्नं बृहदि द्वयं वृषं तु वमिकासघ्नं रक्तपित्तहरं परम् कारवेल्लं सकडुगं दीपनं कभजित्परं वार्तागं कडुतित्तोष्णं मधुरं कभवादजित् सक्षारमग्निजननं हृद्यं रुच्यमपित्तलम् കരീരമാധ്മാനകരം കഷായം സ്വാദു തിക്തകം കോഷാദഗാവത്ഗുജഗൗ ഭേദിദീപനൗ തുലീയോ ഹിമോരുക്ഷ സ്വാദുപാകരസോ ലഘു മദപിത്ത വിഷാസ്രഘ്ന മുഞ്ജാദം വാദപിത്തജിൽ സ്നിഗ്ധം ശീതം ഗുരു സ്വാദു ബ്രഹ്മണം ശുക്രത്പ്പരം ഗുർവീസരാതു പാലങ്ക मदघ्नी चाप्युबोधगा पालङ्ग्यावत् स्मृतश्चञ्जुः स तु सङ्ग्रहणात्मग विदारी वादपित्तघ्नी मूत्रला स्वादुशीतला जीवनी बृह्मणी गुर्वी गुर्वीवृष्या रसायनं चक्षुष्या सर्वदोषघ्नी जीवन्ती कूष्माण्डतुम्बकालिङ्ग कर्कार्वेर्वारुतिण्डिशं तथा त्रपुसचीनागचिर्भडं कभवादकृद् भेदि विष्टम्भ्यभिष्यन्ति स्वादुपागरसं गुरु वल्लीफलानां प्रवरं कूष्माण्डं वादपित्तजिद् वस्तिशुद्धिकरं वृष्यं त्रपुसं त्वदिमूत्रणम् तुम्बं रूक्षतरं ग्राहि कालिङ्गैर्वारुचिर्भणम् ിത്തഹരം ശീതം വിദ്യ പക്വമോന്യഥ ശീർണവൃന്ദം സക്ഷാരം പിളം കഭവാദി റോജനം ദീപനം ഹൃദ്യം അഷ്ടീലാഹനു ലഘു മൃണാളവിശാലൂഗക്കുദോൽപ്പലലകഷേലൂട ശൃംഗാടകസേരുഗം കൗഞ്ചാദനം കലോഡ്യം ച रूक्षं ग्राहिहिमं गुरु कळम्बनालिगामाश्रकुडिञ्जरकुदुम्बगं चिल्लीलट्वागलोणीगाकुरूडगगवेधुगं जीवन्तचुच्वेडगजयवशागसुवर्चलाः आलुगानि च सर्वाणि तथासूप्यानि लक्ष्मणं स्वादुरूक्षं सलवणं वादश्लेष्मकरं गुरु ശീതളം സൃഷ്ടവിൺമൂത്രം പ്രായവിഷ്ടഭ്യജീര്യതി സ്വിം നിഷീഡിതരസം സ്നേഹ്യം നാതിദോഷം ലഘുപത്രാ ചി സാസ്തുഗസമാമതീവരുണം സ്വാദു സതിക്തം കഭവാദി വർഷാഭോ കാളാഗം ചാരം കടുതിക്കും ദീപനം ഭേദനം ഹി गरशोभकभानिलान् दीपना कभवादघ्नाश्चिरिविल्वाङ्गुराः सराः शदावर्यङ्गुरास्तिक्ता वृष्या दोषत्रयापहाः रुक्षो वंशकरीरस्तु विदाही वादपित्तल पत्तूरो दीपनस्तिक्तः प्लीहर्षः कभवादजिल् കൃമോൽക്ളേദൻ കാസമർദേൽസര രുൂക്ഷോഷമം കൗസുഭം ഗുരുത്തകരം സരം ഗുരുൂഷം സാർഷവം ബദ്ധവിൺമൂത്രം സർവോഷമരസം കിഞ്ചിക്ഷാരം സതികം തന്മൂലകം ദോഷഹരം ലഘു സോഷം നിയച്ഛതി गुल्मगासक्षयश्वासव्रणनेत्रगलामयान् स्वराग्निसादोदावर्त पीनसांश्च महत्पुनरसेपागेजकडुगम् उष्णवीर्यं तृदोषकृद् गुर्वभिष्यन्ति च स्निग्धसिद्धं तदभिवादजिल् वादश्लेष्महरं शुष्कं सर्वम् आमं तु दोषणं कडूष्णो वादकभहा पिण्डालु पित्तवर्धन कुढेरशिग्रुसुरस सुमुखासुरिभूस्तृणं भणिज्यर्जगजम्बीरप्रभृति ग्राहि चालनं विदाहि कडुरूक्षोष्णं हृद्यं दीपनरोजनं दृक्शुक्रकृमिहृत्तीक्ष्णं दोषोत्क्लेशकरं लघु हिध्वाकाशविषश्वासपार्श्वरुक्पूदिगन्धः सुमुखो नादिविदाहीगरशोभः आर्द्रिगातिक्तमधुरा मूत्रला न च पित्तकृ लशुनो भृशतीक्ष्णोष्ण कडुपागरसः सर हृद्य केश्यो गुरुर्वृष्य स्निग्धो रोजनदीवन भग्नसन्धानकृद्बल्यो रक्तपित्तप्रदूषण किलासकुष्ठगुल्मार्षो मेहकृमिकभानिलान् सहिध्मा पीनसश्वासकासान्हन्ति रसायनम् पलाण्डुस्तद्गुणान्यूनः श्लेष्मळो नादिपित्तल कभवादार्शसाम्पथ्य स्वेदेभ्यवहृदौ तथा तीक्ष्णो गृञ्जनगो ग्राही पित्तिनां हितकृन्नस दीपनसूरणोरुच्य कभघ्नो विशदो लघु विशेषादर्शसाम्पथ्य भूगन्धस्त्वदिदोष पत्रे पुष्पे भले नाले कन्दे जगुरुदा क्रमाद् वराशाकेषु जीवन्ती साशवं त्ववरं परं वृष्या चक्षुष्या सृष्टमूत्रविट् स्वादुपागरसा स्निग्धा सकषाय हिमा निहन्त्यनिलपित्तास्रिक्तास्यत्वमदात्ययान् तृष्णाकासश्रमश्वास स्वरभेदक्षतक्षयान् उद्रिक्तपित्ताञ्जयति त्रीन्दोषान्स्वादुडाढिमं पित्ताविरोधि नात्युष्णमम्लं वादकभावहं सर्वं हृद्यं लघु स्निग्धं ग्राहिरोजनदीपनम् मोजघर्जूरपनस नालिगेरपरूषगम् आम्रादतालकाश्मर्य राजादनमधूगजं सौवीरबदराङ्गोलभल्गुश्लेष्मादगोद्भवं वादामाभिषुगाक्षोडमुकूलकनिकोचगम् उरुमाणं प्रियालम् च बृह्मणं गुरुशीतलं दाहक्षदक्षयहरं रक्तपित्तप्रसादनम् स्वादुपागरसं स्निग्धम् विष्टम्भि कभशुक्रकृल् भलं तु पित्तलं तालं सरं काश्मर्यजं हिमं शकृन्मूत्रविबन्धघ्नम् केश्यं मेध्यं रसायनं वादामाद्युष्णवीर्यं तु कभपित्तकरं सरं परं वादहरं स्निग्धम् अनुष्णं तु प्रियाळजम् प्रियालमज्जा मधुरो വൃശ്യ പിലമജ്ജാഗുണൈസ്തൃഛർി കാസജി ചക്വം സുദുർജരം വിംം ദോഷളം പൂതിമാരുദം ദീപനം കഭവാദ്നം ബാളം ഗ്രാഹ്യുഭയം ചതൽ കിത്ഥമാമം കണ്ഡഘ്നം ദോഷളം ദോഷഖാതി പക്വം ഹിദ്മാവമധുജി ഷാപഹം ജാമ്പം ഗുരുവിഷ്ടംഭി ശീതളം ഭൃശവാദളം സംഗ്രാഹി മൂത്രശൃദോരഠ്യം കഭ പിസ്രകൃത് ബാളം ബദ്ധാസ്ഥി കഭ പിത്തകൃത് ഗുർവാമ്രം വാദജിത് പക്വം സ്വാദുവം കഭശുക്കൃ वृक्षाम्लं ग्राहिरूक्षोष्णं वादश्लेष्महरं लघु शम्या गुरूष्णं केशघ्नं रूक्षं पीलुदुपित्तलं कभवादहरं भेदि प्लीहर्ष कृमिगुल्मनुत् सतिक्तं स्वादु यत्पीलु नात्युष्णं ततृदोषजिल् त्वक्तिक्तकडुगास्निग्धामादुलुङ्गस्य वादजिल् ब्रह्मणं मधुरं मांसं वादपित्तहरं गुरु लघुतल्केसरं कासश्वासहिद्मा मदात्ययान् आस्यशोषानिलश्लेष्म बिबन्धच्छर्द्यरोजगान् गुल्मोदरार्शचूलानि मन्दाग्नित्वं च नाशयेद् भल्लादगस्य त्वङ्मांसं बृंहणं स्वादुशीदलं तदस्थ्यग्निसमं मेध्यम् കഭവാദഹരം പരം സ്വാദ്വം ശീതമുഷ്ണ ദ്വിധാ പാളേ വദം ഗുരു രുച്യമത്യഗ്നിശമനം രുച്യം മധുരമാരുഗം പക്വമാശു ജരാമ്യാദി നാത്യുഷ്ണുരുദോഷം ദ്രാക്ഷാപരൂഷം ചാർദ്രമം പിദം ഗുരുഷവീര്യം വാദ്നം സരം സകരമർദഗം तथाम्लं कोलकर्कन्धु लघुजाम्रादकारुगम् ऐरावदं दन्तशषं सदूदं मृगलिण्डिगम् नाधिपित्तकरं पक्वं शुष्कं च करमर्दकम् दीपनं भेदनं शुष्कम् अम्लीकाकोलयो भलं तृष्णाश्रमक्लमच्छेदि लघ्विष्टं कभवादयो फलानामवरं तत्र ലഘുജം സർവോഷൽ ഹിമാനലോഷ്ണുർവാദവ്യളലാതിദൂഷിതം ജന്തുജുഷ്ടം ജലേ മഗ്നം അഭൂമിജമനർവം അന്യധാന്യുദം ഹീനവീര്യം ജീർണദയാദിചം തജേത്തധാശാഗം രുക്ഷസിദ്ധമകോമളം അസഞ്ചാതരസം തദ്ുഷ്കൂലാ प्रायेण फलमप्येवं तथामं विल्ववर्जितम् विष्यन्ति लवणं सर्वं सूक्ष्मं सृष्टमलं मृदु वादघ्नं पागितीक्ष्णोष्णं रोजनं कफपित्तकृल् सैन्धवं तत्र सस्वादु वृष्यं हृद्यं तृदोषनु लघ्वनुष्णं दृशपथ्यम् अविदाह्यग्निदीपनम् लघुसंवर्चलं हृद्यं सुगन्ध्युद्गारशोधनम् कडुपागं विबन्धघ्नम् दीपनीयं रुचिप्रदम् ऊर्ध्वाधकभवादानुलोमनम् दीपनं विडं विबन्धानाहविष्टम्भशूलगौरवनाशनम् विपाके स्वादुसामुद्रं गुरुश्लेष्मविवर्धनम् सतिक्तकडुगक्षारम् तीक्ष्णमुत्क्लेदि चौद्भिदम् कृष्णे सौवर्चलगुणा लवणे गन्धवर्जिताः रोमगं लघु पांसूत्थं सक्षारं श्लष्मळं गुरु लवणानां प्रयोगेतु सैन्धवादिप्रयोजयेद् गुल्महृद्ग्रहणी पाण्डु प्लीहानाहगलामयान् श्वासार्शकभकासांश्च शमयेद्यवशूगज क्षार सर्वश्च परमं कृमिजिल्लघु पित्ताश्रुद्दूषण पागी छेद्यहृद्यो विदारण अपथ्यकडुलावण्याद् शुक्लौज केशचक्षुषाम् हिङ्गुवादकभानाहशूलघ्नम् पित्तकोपनं कडुबागरसं रुच्यं दीपनं पाचनं लघु कषाया पागे वृक्षाविलवणा लघु पाजनी मेध्या वयसस्थाबनीपरम् उष्णवीर्या सरायुष्या बुद्धीन्द्रियबलप्रदा कुष्ठवैवर्ण्यवैश्वर्य पुराणविषमज्वरान् शिरोक्षिपाण्डुहृद्रोग कामलाग्रहणीगदान् सशोषशोभादीसारमेधमोहवमिकृमीन् श्वासकास श्वासकासप्रसेगार्श प्लीहानाहगरोदरं विबन्धं स्रोदसां गुल्मूरुस्तम्भमरोजगम् हरीदगीजयेद्व्याधीं स्तांस्तांश्च कभवादजान् तद्वदामलगं शीतमम्लं पित्तकभापहम् कडुपागेहिमं केश्यम् अक्षमीषच्च तद्गुणम् इयं रसायनवरा त्रिभलाक्ष्यामया वहा रोबणी त्वग्गदक्लेद मेधोमेहकभास्रजिल् सकेसरं च दुर्जातं त्वक्पत्रैलं त्रिजातकं पित्तप्रगोपि तीक्ष्णोष्णं रूक्षं रोजनदीपनम् रसे पागेजकडुगं कवघ्नं मरिजं लघु श्लेष्मळा स्वादुषीदार्द्रा गुर्वी स्निग्धा च पिप्पली सा शुष्का विपरीदाद स्निग्धा वृष्या रसे कडु स्वादुपागानिलश्लेष्म श्वासकासापः सरा नतामत्युपयुञ्जीद रसायनविधिं विना नागरं दीपनं वृष्यं ग्राहि हृद्यं विबन्धनुत् रुच्यं लघु स्वादुपागं स्निग्धोष्णं कभवादजिल् तद्वदार्द्रगमेतच्च त्रयं त्रिगडुगं जयेद स्थौल्याग्निसदनश्वासकासश्लीपदपीनसान् चविगापिपलीमूलं मरिजाल्पान्तरं गुणैः चित्रगोऽग्निसमः पागे शोभार्षकृमिकुष्ठः पञ्चकोलगमेतच्च मरिजेन विना गुल्म प्लीहोदरानाह शूलघ्नं दीपनं परं विल्वकाश्मर्यतर्कारी पाडलाडुण्डुगैर्महद् जयेत्कषायतिक्तोष्णं पञ्चमूलं कभानिलौ ह्रस्वं बृहत्यंशुमदीद्वयगोक्षुरगैः स्मृतम् സ്വാദുപാകരസം നാതിശീതോഷം സർവോഷജി ബലാനർനവൈരണ്ട ശശൂർപ്പർദ്വയതു മധ്യമം കഭവാദഘ്നം നാദിപിത്തകരം സരം അഭീരുവീരാജീവന്തീ ജീവകർഷ സ്മൃതം ജീവനഖ്യം ചുഷ്യം വൃഷ്യം പിത്താനിലാപഹം तृणाख्यं पित्तजिद् दर्भकाशेक्षुशरशालिभिः शूगशिम्बीजपक्वान्नमांसशागफलौषधैः वर्गिदैरन्नलेशोऽयमुक्तो नित्योपयोगिग इति श्रीवैद्यपदिसिंहगुप्तसूनु श्रीमद्वाग्भडविरचितायामष्टाङ्गहृदयसंहितायां सूत्रस्थाने अन्नस्वरूपविज्ञानो नाम षष्ठोऽध्यायः